अथ श्री लक्ष्मी कुबेर स्तोत्रम्। कुबेरं लक्ष्म्यां सह वन्दे नित्यं धनदं प्रभुं, यस्य स्मरणमात्रेण सर्ववित्तं प्रयच्छति। सिंहासनस्थितां देवीं पद्महस्तां मनोनुतां कुबेर अङ्कसमासीनां ध्यायामि शुभदां शुभां। नमः पद्मालयायै च नमः पद्मप्रियाय च नमः श्रीकुबेरायै च धनदाय नमोऽस्तु ते। सर्वलक्ष्म्यात्मकं रूपं सर्वसिद्धिप्रदं शुभं, यत्र तिष्ठति लक्ष्मीश्च कुबेरस्तत्र रक्षकः। न वित्तं न च वैभाग्यं लभ्यते निष्क्रियात्मनः। कुबेरलक्ष्म्योः ध्यानं तु सर्वकामफलप्रदं, यत्र मन्त्राः पठ्यन्ते श्रद्धया भक्तिभावितः, तत्र लक्ष्मीः स्थिरा नित्यं कुबेरश्च धनाधिपः। स्वर्णरत्नविभूष्यौ तौ सौम्यौ करुणयान्वितौ, सदा भक्तगृहद्वारे लक्ष्मीकुबेरौ प्रतिष्ठितौ। अर्चनं ध्यानसंयुक्तं नित्यं यो मानवः हरिं, तस्य वित्तं च यशः च सदा तिष्ठति निश्चितं। कुबेरलक्ष्म्यौ नित्यं च हृदये मम संस्थितौ, यौ ददातः सुखं शान्तिं तौ नमामि पुनः पुनः। कुबेरं लक्ष्म्यां सह वन्दे नित्यं धनदं प्रभुं, यस्य स्मरणमात्रेण सर्ववित्तं प्रयच्छति। सिंहासनस्थितां देवीं पद्महस्तां मनोनुतां कुबेर अङ्कसमासीनां ध्यायामि शुभदां शुभां। नमः पद्मालयायै च नमः पद्मप्रियाय च नमः श्रीकुबेरायै च धनदाय नमोऽस्तु ते। सर्वलक्ष्म्यात्मकं रूपं सर्वसिद्धिप्रदं शुभं, यत्र तिष्ठति लक्ष्मीश्च कुबेरस्तत्र रक्षकः। न वित्तं न च वैभाग्यं लभ्यते निष्क्रियात्मनः। कुबेरलक्ष्म्योः ध्यानं तु सर्वकामफलप्रदं, यत्र मन्त्राः पठ्यन्ते श्रद्धया भक्तिभावितः, तत्र लक्ष्मीः स्थिरा नित्यं कुबेरश्च धनाधिपः। स्वर्णरत्नविभूष्यौ तौ सौम्यौ करुणयान्वितौ, सदा भक्तगृहद्वारे लक्ष्मीकुबेरौ प्रतिष्ठितौ। अर्चनं ध्यानसंयुक्तं नित्यं यो मानवः हरिं, तस्य वित्तं च यशः च सदा तिष्ठति निश्चितं। कुबेरलक्ष्म्यौ नित्यं च हृदये मम संस्थितौ, यौ ददातः सुखं शान्तिं तौ नमामि पुनः पुनः। कुबेरं लक्ष्म्यां सह वन्दे नित्यं धनदं प्रभुं, यस्य स्मरणमात्रेण सर्ववित्तं प्रयच्छति। सिंहासनस्थितां देवीं पद्महस्तां मनोनुतां कुबेर अङ्कसमासीनां ध्यायामि शुभदां शुभां। नमः पद्मालयायै च नमः पद्मप्रियाय च नमः श्रीकुबेरायै च धनदाय नमोऽस्तु ते। सर्वलक्ष्म्यात्मकं रूपं सर्वसिद्धिप्रदं शुभं, यत्र तिष्ठति लक्ष्मीश्च कुबेरस्तत्र रक्षकः। न वित्तं न च वैभाग्यं लभ्यते निष्क्रियात्मनः। कुबेरलक्ष्म्योः ध्यानं तु सर्वकामफलप्रदं, यत्र मन्त्राः पठ्यन्ते श्रद्धया भक्तिभावितः, तत्र लक्ष्मीः स्थिरा नित्यं कुबेरश्च धनाधिपः। स्वर्णरत्नविभूष्यौ तौ सौम्यौ करुणयान्वितौ, सदा भक्तगृहद्वारे लक्ष्मीकुबेरौ प्रतिष्ठितौ। अर्चनं ध्यानसंयुक्तं नित्यं यो मानवः हरिं, तस्य वित्तं च यशः च सदा तिष्ठति निश्चितं। कुबेरलक्ष्म्यौ नित्यं च हृदये मम संस्थितौ, यौ ददातः सुखं शान्तिं तौ नमामि पुनः पुनः। कुबेरं लक्ष्म्यां सह वन्दे नित्यं धनदं प्रभुं। यस्य स्मरणमात्रेण सर्ववित्तं प्रयच्छति। सिंहासनस्थितां देवीं पद्महस्तां मनोनुतां कुबेर अङ्कसमासीनां ध्यायामि शुभदां शुभां। नमः पद्मालयायै च नमः पद्मप्रियाय च नमः श्रीकुबेरायै च धनदाय नमोऽस्तु ते। सर्वलक्ष्म्यात्मकं रूपं सर्वसिद्धिप्रदं शुभं। यत्र तिष्ठति लक्ष्मीश्च कुबेरस्तत्र रक्षकः। न वित्तं न च वैभाग्यं लभ्यते निष्क्रियात्मनः। कुबेरलक्ष्म्योः ध्यानं तु सर्वकामफलप्रदं। यत्र मन्त्राः पठ्यन्ते श्रद्धया भक्तिभावितः तत्र लक्ष्मीः स्थिरा नित्यं कुबेरश्च धनाधिपः। स्वर्णरत्नविभूष्यौ तौ सौम्यौ करुणयान्वितौ सदा भक्तगृहद्वारे लक्ष्मीकुबेरौ प्रतिष्ठितौ। अर्चनं ध्यानसंयुक्तं नित्यं यो मानवः हरिं तस्य वित्तं च यशः च सदा तिष्ठति निश्चितं। कुबेरलक्ष्म्यौ नित्यं च हृदये मम संस्थितौ। यौ ददातः सुखं शान्तिं तौ नमामि पुनः पुनः। कुबेरं लक्ष्म्यां सह वन्दे नित्यं धनदं प्रभुं। यस्य स्मरणमात्रेण सर्ववित्तं प्रयच्छति। सिंहासनस्थितां देवीं पद्महस्तां मनोनुतां कुबेर अङ्कसमासीनां ध्यायामि शुभदां शुभां। नमः पद्मालयायै च नमः पद्मप्रियाय च नमः श्रीकुबेरायै च धनदाय नमोऽस्तु ते। सर्वलक्ष्म्यात्मकं रूपं सर्वसिद्धिप्रदं शुभं। यत्र तिष्ठति लक्ष्मीश्च कुबेरस्तत्र रक्षकः। न वित्तं न च वैभाग्यं लभ्यते निष्क्रियात्मनः। कुबेरलक्ष्म्योः ध्यानं तु सर्वकामफलप्रदं। यत्र मन्त्राः पठ्यन्ते श्रद्धया भक्तिभावितः तत्र लक्ष्मीः स्थिरा नित्यं कुबेरश्च धनाधिपः। स्वर्णरत्नविभूष्यौ तौ सौम्यौ करुणयान्वितौ सदा भक्तगृहद्वारे लक्ष्मीकुबेरौ प्रतिष्ठितौ। अर्चनं ध्यानसंयुक्तं नित्यं यो मानवः हरिं तस्य वित्तं च यशः च सदा तिष्ठति निश्चितं। कुबेरलक्ष्म्यौ नित्यं च हृदये मम संस्थितौ। यौ ददातः सुखं शान्तिं तौ नमामि पुनः पुनः। कुबेरं लक्ष्म्यां सह वन्दे नित्यं धनदं प्रभुं। यस्य स्मरणमात्रेण सर्ववित्तं प्रयच्छति। सिंहासनस्थितां देवीं पद्महस्तां मनोनुतां कुबेर अङ्कसमासीनां ध्यायामि शुभदां शुभां। नमः पद्मालयायै च नमः पद्मप्रियाय च नमः श्रीकुबेरायै च धनदाय नमोऽस्तु ते। सर्वलक्ष्म्यात्मकं रूपं सर्वसिद्धिप्रदं शुभं। यत्र तिष्ठति लक्ष्मीश्च कुबेरस्तत्र रक्षकः। न वित्तं न च वैभाग्यं लभ्यते निष्क्रियात्मनः। कुबेरलक्ष्म्योः ध्यानं तु सर्वकामफलप्रदं। यत्र मन्त्राः पठ्यन्ते श्रद्धया भक्तिभावितः तत्र लक्ष्मीः स्थिरा नित्यं कुबेरश्च धनाधिपः। स्वर्णरत्नविभूष्यौ तौ सौम्यौ करुणयान्वितौ सदा भक्तगृहद्वारे लक्ष्मीकुबेरौ प्रतिष्ठितौ। अर्चनं ध्यानसंयुक्तं नित्यं यो मानवः हरिं तस्य वित्तं च यशः च सदा तिष्ठति निश्चितं। कुबेरलक्ष्म्यौ नित्यं च हृदये मम संस्थितौ। यौ ददातः सुखं शान्तिं तौ नमामि पुनः पुनः। कुबेरं लक्ष्म्यां सह वन्दे नित्यं धनदं प्रभुं। यस्य स्मरणमात्रेण सर्ववित्तं प्रयच्छति। सिंहासनस्थितां देवीं पद्महस्तां मनोनुतां कुबेर अङ्कसमासीनां ध्यायामि शुभदां शुभां। नमः पद्मालयायै च नमः पद्मप्रियाय च नमः श्रीकुबेरायै च धनदाय नमोऽस्तु ते। सर्वलक्ष्म्यात्मकं रूपं सर्वसिद्धिप्रदं शुभं यत्र तिष्ठति लक्ष्मीश्च कुबेरस्तत्र रक्षकः। न वित्तं न च वैभाग्यं लभ्यते निष्क्रियात्मनः। कुबेरलक्ष्म्योः ध्यानं तु सर्वकामफलप्रदं। यत्र मन्त्राः पठ्यन्ते श्रद्धया भक्तिभावितः तत्र लक्ष्मीः स्थिरा नित्यं कुबेरश्च धनाधिपः। स्वर्णरत्नविभूष्यौ तौ सौम्यौ करुणयान्वितौ सदा भक्तगृहद्वारे लक्ष्मीकुबेरौ प्रतिष्ठितौ। अर्चनं ध्यानसंयुक्तं नित्यं यो मानवः हरिं तस्य वित्तं च यशः च सदा तिष्ठति निश्चितं। कुबेरलक्ष्म्यौ नित्यं च हृदये मम संस्थितौ यौ ददातः सुखं शान्तिं तौ नमामि पुनः पुनः। कुबेरं लक्ष्म्यां सह वन्दे नित्यं धनदं प्रभुं यस्य स्मरणमात्रेण सर्ववित्तं प्रयच्छति। सिंहासनस्थितां देवीं पद्महस्तां मनोनुतां कुबेर अङ्कसमासीनां ध्यायामि शुभदां शुभां। नमः पद्मालयायै च नमः पद्मप्रियाय च नमः श्रीकुबेरायै च धनदाय नमोऽस्तु ते। सर्वलक्ष्म्यात्मकं रूपं सर्वसिद्धिप्रदं शुभं यत्र तिष्ठति लक्ष्मीश्च कुबेरस्तत्र रक्षकः। न वित्तं न च वैभाग्यं लभ्यते निष्क्रियात्मनः। कुबेरलक्ष्म्योः ध्यानं तु सर्वकामफलप्रदं। यत्र मन्त्राः पठ्यन्ते श्रद्धया भक्तिभावितः तत्र लक्ष्मीः स्थिरा नित्यं कुबेरश्च धनाधिपः। स्वर्णरत्नविभूष्यौ तौ सौम्यौ करुणयान्वितौ सदा भक्तगृहद्वारे लक्ष्मीकुबेरौ प्रतिष्ठितौ। अर्चनं ध्यानसंयुक्तं नित्यं यो मानवः हरिं तस्य वित्तं च यशः च सदा तिष्ठति निश्चितं। कुबेरलक्ष्म्यौ नित्यं च हृदये मम संस्थितौ यौ ददातः सुखं शान्तिं तौ नमामि पुनः पुनः। कुबेरं लक्ष्म्यां सह वन्दे नित्यं धनदं प्रभुं यस्य स्मरणमात्रेण सर्ववित्तं प्रयच्छति। सिंहासनस्थितां देवीं पद्महस्तां मनोनुतां कुबेर अङ्कसमासीनां ध्यायामि शुभदां शुभां। नमः पद्मालयायै च नमः पद्मप्रियाय च नमः श्रीकुबेरायै च धनदाय नमोऽस्तु ते। सर्वलक्ष्म्यात्मकं रूपं सर्वसिद्धिप्रदं शुभं यत्र तिष्ठति लक्ष्मीश्च कुबेरस्तत्र रक्षकः। न वित्तं न च वैभाग्यं लभ्यते निष्क्रियात्मनः। कुबेरलक्ष्म्योः ध्यानं तु सर्वकामफलप्रदं। यत्र मन्त्राः पठ्यन्ते श्रद्धया भक्तिभावितः तत्र लक्ष्मीः स्थिरा नित्यं कुबेरश्च धनाधिपः। स्वर्णरत्नविभूष्यौ तौ सौम्यौ करुणयान्वितौ सदा भक्तगृहद्वारे लक्ष्मीकुबेरौ प्रतिष्ठितौ। अर्चनं ध्यानसंयुक्तं नित्यं यो मानवः हरिं तस्य वित्तं च यशः च सदा तिष्ठति निश्चितं। कुबेरलक्ष्म्यौ नित्यं च हृदये मम संस्थितौ यौ ददातः सुखं शान्तिं तौ नमामि पुनः पुनः। कुबेरं लक्ष्म्यां सह वन्दे नित्यं धनदं प्रभुं यस्य स्मरणमात्रेण सर्ववित्तं प्रयच्छति। सिंहासनस्थितां देवीं पद्महस्तां मनोनुतां कुबेर अङ्कसमासीनां ध्यायामि शुभदां शुभां। नमः पद्मालयायै च नमः पद्मप्रियाय च नमः श्रीकुबेरायै च धनदाय नमोऽस्तु ते। सर्वलक्ष्म्यात्मकं रूपं सर्वसिद्धिप्रदं शुभं यत्र तिष्ठति लक्ष्मीश्च कुबेरस्तत्र रक्षकः। न वित्तं न च वैभाग्यं लभ्यते निष्क्रियात्मनः। कुबेरलक्ष्म्योः ध्यानं तु सर्वकामफलप्रदं यत्र मन्त्राः पठ्यन्ते श्रद्धया भक्तिभावितः तत्र लक्ष्मीः स्थिरा नित्यं कुबेरश्च धनाधिपः। स्वर्णरत्नविभूष्यौ तौ सौम्यौ करुणयान्वितौ सदा भक्तगृहद्वारे लक्ष्मीकुबेरौ प्रतिष्ठितौ। अर्चनं ध्यानसंयुक्तं नित्यं यो मानवः हरिं तस्य वित्तं च यशः च सदा तिष्ठति निश्चितं। कुबेरलक्ष्म्यौ नित्यं च हृदये मम संस्थितौ यौ ददातः सुखं शान्तिं तौ नमामि पुनः पुनः। कुबेरं लक्ष्म्यां सह वन्दे नित्यं धनदं प्रभुं यस्य स्मरणमात्रेण सर्ववित्तं प्रयच्छति। सिंहासनस्थितां देवीं पद्महस्तां मनोनुतां कुबेर अङ्कसमासीनां ध्यायामि शुभदां शुभां। नमः पद्मालयायै च नमः पद्मप्रियाय च नमः श्रीकुबेरायै च धनदाय नमोऽस्तु ते। सर्वलक्ष्म्यात्मकं रूपं सर्वसिद्धिप्रदं शुभं यत्र तिष्ठति लक्ष्मीश्च कुबेरस्तत्र रक्षकः। न वित्तं न च वैभाग्यं लभ्यते निष्क्रियात्मनः। कुबेरलक्ष्म्योः ध्यानं तु सर्वकामफलप्रदं यत्र मन्त्राः पठ्यन्ते श्रद्धया भक्तिभावितः तत्र लक्ष्मीः स्थिरा नित्यं कुबेरश्च धनाधिपः। स्वर्णरत्नविभूष्यौ तौ सौम्यौ करुणयान्वितौ सदा भक्तगृहद्वारे लक्ष्मीकुबेरौ प्रतिष्ठितौ। अर्चनं ध्यानसंयुक्तं नित्यं यो मानवः हरिं तस्य वित्तं च यशः च सदा तिष्ठति निश्चितं। कुबेरलक्ष्म्यौ नित्यं च हृदये मम संस्थितौ यौ ददातः सुखं शान्तिं तौ नमामि पुनः पुनः। कुबेरं लक्ष्म्यां सह वन्दे नित्यं धनदं प्रभुं यस्य स्मरणमात्रेण सर्ववित्तं प्रयच्छति। सिंहासनस्थितां देवीं पद्महस्तां मनोनुतां कुबेर अङ्कसमासीनां ध्यायामि शुभदां शुभां। नमः पद्मालयायै च नमः पद्मप्रियाय च नमः श्रीकुबेरायै च धनदाय नमोऽस्तु ते। सर्वलक्ष्म्यात्मकं रूपं सर्वसिद्धिप्रदं शुभं यत्र तिष्ठति लक्ष्मीश्च कुबेरस्तत्र रक्षकः। न वित्तं न च वैभाग्यं लभ्यते निष्क्रियात्मनः। कुबेरलक्ष्म्योः ध्यानं तु सर्वकामफलप्रदं यत्र मन्त्राः पठ्यन्ते श्रद्धया भक्तिभावितः तत्र लक्ष्मीः स्थिरा नित्यं कुबेरश्च धनाधिपः। स्वर्णरत्नविभूष्यौ तौ सौम्यौ करुणयान्वितौ सदा भक्तगृहद्वारे लक्ष्मीकुबेरौ प्रतिष्ठितौ। अर्चनं ध्यानसंयुक्तं नित्यं यो मानवः हरिं तस्य वित्तं च यशः च सदा तिष्ठति निश्चितं। कुबेरलक्ष्म्यौ नित्यं च हृदये मम संस्थितौ यौ ददातः सुखं शान्तिं तौ नमामि पुनः पुनः। कुबेरं लक्ष्म्यां सह वन्दे नित्यं धनदं प्रभुं यस्य स्मरणमात्रेण सर्ववित्तं प्रयच्छति। सिंहासनस्थितां देवीं पद्महस्तां मनोनुतां। कुबेर अङ्क समासीनां ध्यायामि शुभदां शुभां। नमः पद्मालयायै च नमः पद्मप्रियाय च नमः श्रीकुबेरायै च धनदाय नमोऽस्तु ते। सर्वलक्ष्म्यात्मकं रूपं सर्वसिद्धिप्रदं शुभं यत्र तिष्ठति लक्ष्मीश्च कुबेरस्तत्र रक्षकः। न वित्तं न च वैभाग्यं लभ्यते निष्क्रियात्मनः। कुबेरलक्ष्म्योः ध्यानं तु सर्वकामफलप्रदं यत्र मन्त्राः पठ्यन्ते श्रद्धया भक्तिभावितः तत्र लक्ष्मीः स्थिरा नित्यं कुबेरश्च धनाधिपः। स्वर्णरत्नविभूष्यौ तौ सौम्यौ करुणयान्वितौ सदा भक्तगृहद्वारे लक्ष्मीकुबेरौ प्रतिष्ठितौ। अर्चनं ध्यानसंयुक्तं नित्यं यो मानवः हरिं तस्य वित्तं च यशः च सदा तिष्ठति निश्चितं। कुबेरलक्ष्म्यौ नित्यं च हृदये मम संस्थितौ यौ ददातः सुखं शान्तिं तौ नमामि पुनः पुनः। कुबेरं लक्ष्म्यां सह वन्दे नित्यं धनदं प्रभुं यस्य स्मरणमात्रेण सर्ववित्तं प्रयच्छति। सिंहासनस्थितां देवीं पद्महस्तां मनोनुतां कुबेर अङ्कसमासीनां ध्यायामि शुभदां शुभां। नमः पद्मालयायै च नमः पद्मप्रियाय च नमः श्रीकुबेरायै च धनदाय नमोऽस्तु ते। सर्वलक्ष्म्यात्मकं रूपं सर्वसिद्धिप्रदं शुभं यत्र तिष्ठति लक्ष्मीश्च कुबेरस्तत्र रक्षकः। न वित्तं न च वैभाग्यं लभ्यते निष्क्रियात्मनः। कुबेरलक्ष्म्योः ध्यानं तु सर्वकामफलप्रदं यत्र मन्त्राः पठ्यन्ते श्रद्धया भक्तिभावितः तत्र लक्ष्मीः स्थिरा नित्यं कुबेरश्च धनाधिपः। स्वर्णरत्नविभूष्यौ तौ सौम्यौ करुणयान्वितौ सदा भक्तगृहद्वारे लक्ष्मीकुबेरौ प्रतिष्ठितौ। अर्चनं ध्यानसंयुक्तं नित्यं यो मानवः हरिं तस्य वित्तं च यशः च सदा तिष्ठति निश्चितं। कुबेरलक्ष्म्यौ नित्यं च हृदये मम संस्थितौ यौ ददातः सुखं शान्तिं तौ नमामि पुनः पुनः। कुबेरं लक्ष्म्यां सह वन्दे नित्यं धनदं प्रभुं यस्य स्मरणमात्रेण सर्ववित्तं प्रयच्छति। सिंहासनस्थितां देवीं पद्महस्तां मनोनुतां कुबेर अङ्कसमासीनां ध्यायामि शुभदां शुभां। नमः पद्मालयायै च नमः पद्मप्रियाय च नमः श्रीकुबेरायै च धनदाय नमोऽस्तु ते। सर्वलक्ष्म्यात्मकं रूपं सर्वसिद्धिप्रदं शुभं यत्र तिष्ठति लक्ष्मीश्च कुबेरस्तत्र रक्षकः। न वित्तं न च वैभाग्यं लभ्यते निष्क्रियात्मनः। कुबेरलक्ष्म्योः ध्यानं तु सर्वकामफलप्रदं यत्र मन्त्राः पठ्यन्ते श्रद्धया भक्तिभावितः तत्र लक्ष्मीः स्थिरा नित्यं कुबेरश्च धनाधिपः। स्वर्णरत्नविभूष्यौ तौ सौम्यौ करुणयान्वितौ सदा भक्तगृहद्वारे लक्ष्मीकुबेरौ प्रतिष्ठितौ। अर्चनं ध्यानसंयुक्तं नित्यं यो मानवः हरिं तस्य वित्तं च यशः च सदा तिष्ठति निश्चितं। कुबेरलक्ष्म्यौ नित्यं च हृदये मम संस्थितौ यौ ददातः सुखं शान्तिं तौ नमामि पुनः पुनः। कुबेरं लक्ष्म्यां सह वन्दे नित्यं धनदं प्रभुं यस्य स्मरणमात्रेण सर्ववित्तं प्रयच्छति। सिंहासनस्थितां देवीं पद्महस्तां मनोनुतां कुबेर अङ्कसमासीनां ध्यायामि शुभदां शुभां। नमः पद्मालयायै च नमः पद्मप्रियाय च नमः श्रीकुबेरायै च धनदाय नमोऽस्तु ते। सर्वलक्ष्म्यात्मकं रूपं सर्वसिद्धिप्रदं शुभं यत्र तिष्ठति लक्ष्मीश्च कुबेरस्तत्र रक्षकः। न वित्तं न च वैभाग्यं लभ्यते निष्क्रियात्मनः। कुबेरलक्ष्म्योः ध्यानं तु सर्वकामफलप्रदं। यत्र मन्त्राः पठ्यन्ते श्रद्धया भक्तिभावितः तत्र लक्ष्मीः स्थिरा नित्यं कुबेरश्च धनाधिपः। स्वर्णरत्नविभूष्यौ तौ सौम्यौ करुणयान्वितौ सदा भक्तगृहद्वारे लक्ष्मीकुबेरौ प्रतिष्ठितौ। अर्चनं ध्यानसंयुक्तं नित्यं यो मानवः हरिं तस्य वित्तं च यशः च सदा तिष्ठति निश्चितं। कुबेरलक्ष्म्यौ नित्यं च हृदये मम संस्थितौ यौ ददातः सुखं शान्तिं तौ नमामि पुनः पुनः। कुबेरं लक्ष्म्यां सह वन्दे नित्यं धनदं प्रभुं यस्य स्मरणमात्रेण सर्ववित्तं प्रयच्छति। सिंहासनस्थितां देवीं पद्महस्तां मनोनुतां कुबेर अङ्कसमासीनां ध्यायामि शुभदां शुभां। नमः पद्मालयायै च नमः पद्मप्रियाय च नमः श्रीकुबेरायै च धनदाय नमोऽस्तु ते। सर्वलक्ष्म्यात्मकं रूपं सर्वसिद्धिप्रदं शुभं यत्र तिष्ठति लक्ष्मीश्च कुबेरस्तत्र रक्षकः। न वित्तं न च वैभाग्यं लभ्यते निष्क्रियात्मनः। कुबेरलक्ष्म्योः ध्यानं तु सर्वकामफलप्रदं। यत्र मन्त्राः पठ्यन्ते श्रद्धया भक्तिभावितः तत्र लक्ष्मीः स्थिरा नित्यं कुबेरश्च धनाधिपः। स्वर्णरत्नविभूष्यौ तौ सौम्यौ करुणयान्वितौ सदा भक्तगृहद्वारे लक्ष्मीकुबेरौ प्रतिष्ठितौ। अर्चनं ध्यानसंयुक्तं नित्यं यो मानवः हरिं तस्य वित्तं च यशः च सदा तिष्ठति निश्चितं। कुबेरलक्ष्म्यौ नित्यं च हृदये मम संस्थितौ यौ ददातः सुखं शान्तिं तौ नमामि पुनः पुनः। कुबेरं लक्ष्म्यां सह वन्दे नित्यं धनदं प्रभुं यस्य स्मरणमात्रेण सर्ववित्तं प्रयच्छति। सिंहासनस्थितां देवीं पद्महस्तां मनोनुतां कुबेर अङ्कसमासीनां ध्यायामि शुभदां शुभां। नमः पद्मालयायै च नमः पद्मप्रियाय च नमः श्रीकुबेरायै च धनदाय नमोऽस्तु ते। सर्वलक्ष्म्यात्मकं रूपं सर्वसिद्धिप्रदं शुभं यत्र तिष्ठति लक्ष्मीश्च कुबेरस्तत्र रक्षकः। न वित्तं न च वैभाग्यं लभ्यते निष्क्रियात्मनः। कुबेरलक्ष्म्योः ध्यानं तु सर्वकामफलप्रदं। यत्र मन्त्राः पठ्यन्ते श्रद्धया भक्तिभावितः तत्र लक्ष्मीः स्थिरा नित्यं कुबेरश्च धनाधिपः। स्वर्णरत्नविभूष्यौ तौ सौम्यौ करुणयान्वितौ सदा भक्तगृहद्वारे लक्ष्मीकुबेरौ प्रतिष्ठितौ। अर्चनं ध्यानसंयुक्तं नित्यं यो मानवः हरिं तस्य वित्तं च यशः च सदा तिष्ठति निश्चितं। कुबेरलक्ष्म्यौ नित्यं च हृदये मम संस्थितौ यौ ददातः सुखं शान्तिं तौ नमामि पुनः पुनः। कुबेरं लक्ष्म्यां सह वन्दे नित्यं धनदं प्रभुं यस्य स्मरणमात्रेण सर्ववित्तं प्रयच्छति। सिंहासनस्थितां देवीं पद्महस्तां मनोनुतां कुबेर अङ्कसमासीनां ध्यायामि शुभदां शुभां। नमः पद्मालयायै च नमः पद्मप्रियाय च नमः श्रीकुबेरायै च धनदाय नमोऽस्तु ते। सर्वलक्ष्म्यात्मकं रूपं सर्वसिद्धिप्रदं शुभं यत्र तिष्ठति लक्ष्मीश्च कुबेरस्तत्र रक्षकः। न वित्तं न च वैभाग्यं लभ्यते निष्क्रियात्मनः। कुबेरलक्ष्म्योः ध्यानं तु सर्वकामफलप्रदं। यत्र मन्त्राः पठ्यन्ते श्रद्धया भक्तिभावितः तत्र लक्ष्मीः स्थिरा नित्यं कुबेरश्च धनाधिपः। स्वर्णरत्नविभूष्यौ तौ सौम्यौ करुणयान्वितौ सदा भक्तगृहद्वारे लक्ष्मीकुबेरौ प्रतिष्ठितौ। अर्चनं ध्यानसंयुक्तं नित्यं यो मानवः हरिं तस्य वित्तं च यशः च सदा तिष्ठति निश्चितं। कुबेरलक्ष्म्यौ नित्यं च हृदये मम संस्थितौ यौ ददातः सुखं शान्तिं तौ नमामि पुनः पुनः। कुबेरं लक्ष्म्यां सह वन्दे नित्यं धनदं प्रभुं यस्य स्मरणमात्रेण सर्ववित्तं प्रयच्छति। सिंहासनस्थितां देवीं पद्महस्तां मनोनुतां कुबेर अङ्कसमासीनां ध्यायामि शुभदां शुभां। नमः पद्मालयायै च नमः पद्मप्रियाय च नमः श्रीकुबेरायै च धनदाय नमोऽस्तु ते। सर्वलक्ष्म्यात्मकं रूपं सर्वसिद्धिप्रदं शुभं यत्र तिष्ठति लक्ष्मीश्च कुबेरस्तत्र रक्षकः। न वित्तं न च वैभाग्यं लभ्यते निष्क्रियात्मनः। कुबेरलक्ष्म्योः ध्यानं तु सर्वकामफलप्रदं। यत्र मन्त्राः पठ्यन्ते श्रद्धया भक्तिभावितः तत्र लक्ष्मीः स्थिरा नित्यं कुबेरश्च धनाधिपः। स्वर्णरत्नविभूष्यौ तौ सौम्यौ करुणयान्वितौ सदा भक्तगृहद्वारे लक्ष्मीकुबेरौ प्रतिष्ठितौ। अर्चनं ध्यानसंयुक्तं नित्यं यो मानवः हरिं तस्य वित्तं च यशः च सदा तिष्ठति निश्चितं। कुबेरलक्ष्म्यौ नित्यं च हृदये मम संस्थितौ यौ ददातः सुखं शान्तिं तौ नमामि पुनः पुनः। कुबेरं लक्ष्म्यां सह वन्दे नित्यं धनदं प्रभुं यस्य स्मरणमात्रेण सर्ववित्तं प्रयच्छति। सिंहासनस्थितां देवीं पद्महस्तां मनोनुतां कुबेर अङ्कसमासीनां ध्यायामि शुभदां शुभां। नमः पद्मालयायै च नमः पद्मप्रियाय च नमः श्रीकुबेरायै च धनदाय नमोऽस्तु ते। सर्वलक्ष्म्यात्मकं रूपं सर्वसिद्धिप्रदं शुभं यत्र तिष्ठति लक्ष्मीश्च कुबेरस्तत्र रक्षकः। न वित्तं न च वैभाग्यं लभ्यते निष्क्रियात्मनः। कुबेरलक्ष्म्योः ध्यानं तु सर्वकामफलप्रदं। यत्र मन्त्राः पठ्यन्ते श्रद्धया भक्तिभावितः तत्र लक्ष्मीः स्थिरा नित्यं कुबेरश्च धनाधिपः। स्वर्णरत्नविभूष्यौ तौ सौम्यौ करुणयान्वितौ सदा भक्तगृहद्वारे लक्ष्मीकुबेरौ प्रतिष्ठितौ। अर्चनं ध्यानसंयुक्तं नित्यं यो मानवः हरिं तस्य वित्तं च यशः च सदा तिष्ठति निश्चितं। कुबेरलक्ष्म्यौ नित्यं च हृदये मम संस्थितौ यौ ददातः सुखं शान्तिं तौ नमामि पुनः पुनः।